जय श्री राम, जय हनुमान। प्रिय भक्तों, दुनिया में ऐसा कौन व्यक्ति होगा जो अपार धन दौलत का मालिक नहीं बनना चाहता? अगर आप भी चाहते हैं कि आपकी जिंदगी में समृद्धि, सुख और पैसा बिना रुके आने लगे, तो ये वीडियो सिर्फ और सिर्फ आपके लिए है। क्योंकि आज शनिवार के दिन जो भक्त श्री राम भक्त हनुमान जी की पूजा अर्चना करता है, उस पर शनिदेव स्वयं प्रसन्न हो जाते हैं। आज के इस वीडियो में हम हमारे पूज्य गुरु जी द्वारा बताया गया एक चमत्कारी उपाय भी लेकर आए हैं, जो आपके भाग्य को सिर्फ 7 दिनों में बदल सकता है। कृपया इस वीडियो को अंत तक जरूर देखिए। जो भक्त चैनल पर नए हैं, वो वीडियो को लाइक करें, सब्सक्राइब करें और कमेंट बॉक्स में हनुमान जी के चरणों में अपनी हाजिरी दर्ज करें। प्रिय भक्तों, आज जो मंत्र हम आपके लिए लेकर आए हैं, वो कोई साधारण मंत्र नहीं है। वो एक जागृत शक्ति है, श्री हनुमान जी की कृपा का साक्षात रूप। इस मंत्र को सिर्फ 108 बार सुनिए। अगर समय न हो तो 21 बार ही सुन लीजिए, पर सुनिए जरूर, क्योंकि इसके प्रभाव से आपके दुख, दरिद्रता और रुकावटें समाप्त हो सकती हैं। एक समय की बात है, एक व्यक्ति था, बहुत ही निर्धन। न सिर पर छत थी, न पेट में भरपेट अन्न। वो हर दिन भगवान से रोता, गिड़गिड़ाता। फिर एक दिन एक ब्राह्मण देवता ने उसे बताया, अगर तू अपनी सभी समस्याओं से छुटकारा पाना चाहता है तो आज से ही हनुमान जी के मंत्र का स्मरण शुरू कर दे, क्योंकि हनुमान जी कलयुग के एकमात्र ऐसे देवता हैं जो अपने भक्तों की भक्ति से तुरंत प्रसन्न हो जाते हैं। उस व्यक्ति ने भक्ति भाव से हनुमान जी के धन प्राप्ति मंत्र का जप आरंभ किया और केवल 7 दिनों में उसका जीवन बदल गया। उसे धन मिला, रोजगार मिला और सम्मान भी। प्रिय भक्तों, अब जानिए वह दिव्य और सरल उपाय जिसे आप आज से ही शुरू कर सकते हैं। शनिवार की रात को स्नान करके शुद्ध लाल वस्त्र धारण करें। एक पीपल का पत्ता लें और उस पर चंदन से AUM हनुमते नमः लिखें। इस पत्ते को अपने घर के तिजोरी स्थान या जहां आप पैसे रखते हैं वहां रख दें। फिर उसी स्थान पर बैठकर AUM Shri हनुमते नमः मंत्र का 108 बार जप करें। इस उपाय को लगातार 7 शनिवार तक करें और पूरी श्रद्धा से हनुमान जी से धन, वैभव और उन्नति की प्रार्थना करें। आप देखेंगे कि कैसे चमत्कार आपके जीवन में उतर रहा है। तो भक्तों, देर न करें, आज से ही इस उपाय को अपनाइए और अपने जीवन में बजरंग बली की कृपा को महसूस कीजिए। कमेंट में जय बजरंग बली जरूर लिखें और वीडियो को शेयर करें ताकि हर भक्त हनुमान जी की कृपा से धनवान बने। तो चलिए मंत्र का जाप करें। मनोजवं मारुतेतुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतेतुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतेतुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतेतुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतेतुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं। जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं। श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं। श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं। श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं। श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं। श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं। श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं। श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं। श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं। श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं। श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं। श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं। श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं। श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथं मुख्यं। श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये। मनोजवं मारुतितुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथं मुख्यं श्रीरामदूतं शरणं प्रपद्ये।